ओम श्री गणेशाय नमः। अथ श्री एकदंत गणेश स्तोत्रम्। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात्। तुष्टोर्हर्षसंयुक्ता एकदन्तं गणेश्वरं। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम्। अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाश्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपारचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास् तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं स्वत्मात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदि स्थं तथा ससृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूर्जलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस् तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाचलो वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः
यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यम योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति। अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै तूष्णीं भावं प्रपद्येव नन्रतुर्हर्षंयुताः। सतानुवाच प्रीतात्मा एकदन्तमस्तवयन् वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः। एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणः किल वृणध्वं वरदोऽहं वो दास्यामि मनसीप्सितं। भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं। यम यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवं। मुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धदीनता। एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत्। असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः। तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै। एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः कर्पुटाः सर्वे भक्तियुक्ता गजानन। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टोर्हर्षसंयुक्ता एकदन्तं गणेश्वर। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाश्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास् तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं स्वत्मात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः।
तदेव स्वप्नं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदि स्थं तथा ससृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाचलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै तूष्णीं भावं प्रपद्येव नन्रतुर्हर्षंयुताः सतानुवाच प्रीतात्मा ह्येकदन्तमस्तवयन् वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणः किल वृणध्वं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यम यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवं मुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धदीनता एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः कर्पुटाः सर्वे भक्तियुक्ता गजानन मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टोर्हर्षसंयुक्ता एकदन्तं गणेश्वरं देवर्षय ऊचुः सदात्मरूपं सकलादिभूत
ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाश्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास् तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं स्वत्मात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः तदेव स्वपनं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः सम्प्रेरितं तच्च त्वया हृदि स्थं तथा ससृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाचलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै तूष्णीं भावं प्रपद्येव नन्रतुर्हर्षंयुताः
सतानुवाच प्रीतात्मा एकदन्तमस्तवन् वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः। एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणः किल वृणध्वं वरदोऽहं वो दास्यामि मनसीप्सितम्। भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकम्। यम यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः। पुत्रपौत्रादिकं सर्वं लभते धनधान्यकम् गजाश्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवम्। मुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम्। मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धदीनता। एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं। न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन् मर्त्यः सर्वत्र विजयी भवेत्। नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै। एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः कर्पुटाः सर्वे भक्तियुक्ता गजानन। मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः। प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टुर्हर्षसंयुक्ता एकदन्तं गणेश्वर। देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः। अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाश्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः। विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः। स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास् तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं स्वत्मात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदि स्थं तथा ससृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावात्
तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस्तमेकदन्तं शरणं व्रजामः त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः यदाज्ञया भूर्जलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस्तमेकदन्तं शरणं व्रजामः यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाचलो वै तमेकदन्तं शरणं व्रजामः यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोऽस्तु तमेकदन्तं शरणं व्रजामः गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै तूष्णीं भावं प्रपद्येव नन्रतुर्हर्षंयुताः सतानुवाच प्रीतात्मा एकदन्तमस्तवयन् वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणः किल वृणध्वं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यम यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं लभते धनधान्यकं गजाश्वादिकमत्यन्तं राज्यभोगं लभे ध्रुवं मुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकं मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धदीनता एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रहृष्टा देवतर्षयः ऊचुः कर्पुटाः सर्वे भक्तियुक्ता गजानन मदासुरं सुशान्तं वै दृष्ट्वा विष्णुमुखः सुराः भृग्वादयश्च मुनय एकदन्तं समाययुः प्रणम्य तं प्रपूज्यादौ पुनस्तं नेमुरादरात् तुष्टोर्हर्षसंयुक्ता एकदन्तं गणेश्वर देवर्षय ऊचुः सदात्मरूपं सकलादिभूत ममायिनं सोऽहमचिन्त्य बोधम् अनादिमध्यान्तविहीनमेकं तमेकदन्तं शरणं व्रजामः अनन्तचिद्रोपमयं गणेशं ह्यभेदभेदादिविहीनमाद्यं हृदि प्रकाश्य धरं स्वधीस्थं तमेकदन्तं शरणं व्रजामः विश्वादिभूतं हृदि योगिनां वै प्रत्यक्षरूपेण विभान्तमेकं सदा निरालम्ब समाधिगम्यं तमेकदन्तं शरणं व्रजामः
स्वबिम्बभावेन विलासयुक्तं बिन्दुस्वरूपा रचिता स्वमाया तस्यां स्ववीर्यं प्रददाति यो वै तमेकदन्तं शरणं व्रजामः। त्वदीयवीर्येण समर्थभूता माया तया संरचितं च विश्वं नादात्मकं ह्यात्मतया प्रतीतं तमेकदन्तं शरणं व्रजामः। त्वदीयसत्ताधरमेकदन्तं गणेशमेकं त्रयबोधितारं सेवन्त आपुस्तमजं त्रिसंस्थास् तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरित एव नादस्तेनेदमेवं रचितं जगद वै आनन्दरूपं समभावसंस्थं तमेकदन्तं शरणं व्रजामः। तदेव विश्वं कृपया तवैव सम्भूतमाद्यं तमसा विभातम् अनेकरूपं ह्यजमेकभूतं तमेकदन्तं शरणं व्रजामः। ततस्त्वया प्रेरितमेव तेन सृष्टं सुसूक्ष्मं जगदेकसंस्थं स्वत्मात्मकं श्वेतमनन्तमाद्यं तमेकदन्तं शरणं व्रजामः। तदेव स्वपनं तपसा गणेशं संसिद्धिरूपं विविधं बभूव सदेकरूपं कृपया तवापि तमेकदन्तं शरणं व्रजामः। सम्प्रेरितं तच्च त्वया हृदि स्थं तथा ससृष्टं जगदंशरूपं तेनैव जाग्रन्मयमप्रमेयं तमेकदन्तं शरणं व्रजामः। जाग्रत्स्वरूपं रजसा विभातं विलोकितं तत्कृपया यदेव तदा विभिन्नं भवदेकरूपं तमेकदन्तं शरणं व्रजामः। एवं च सृष्ट्वा प्रकृतिस्वभावात् तदन्तरे त्वं च विभासि नित्यं बुद्धिप्रदाता गणनाथ एकस् तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया भान्ति ग्रहाश्च सर्वे नक्षत्ररूपाणि विभान्ति खेवै आधारहीनानि त्वया धृतानि तमेकदन्तं शरणं व्रजामः। त्वदाज्ञया सृष्टिकरो विधाता त्वदाज्ञया पालक एव विष्णुः त्वदाज्ञया संहरको हरोऽपि तमेकदन्तं शरणं व्रजामः। यदाज्ञया भूर्जलमद्य संस्था यदाज्ञयापः प्रवहन्ति नद्यः सीमां सदा रक्षति वै समुद्रस् तमेकदन्तं शरणं व्रजामः। यदाज्ञया देवगणो दिविस्थो ददाति वै कर्मफलानि नित्यं यदाज्ञया शैलगणाचलो वै तमेकदन्तं शरणं व्रजामः। यदाज्ञया शेष इलाधरो वै यदाज्ञया मोहप्रदश्च कामः यदाज्ञया कालधरोर्यमा च तमेकदन्तं शरणं व्रजामः। यदाज्ञया वाति विभाति वायुर् यदाज्ञयाग्निर्जठरादिसंस्थः यदाज्ञया वै सचराचरं च तमेकदन्तं शरणं व्रजामः। सर्वान्तरे संस्थितमेकगूढं यदाज्ञया सर्वमिदं विभाति अनन्तरूपं हृदि बोधकं वै तमेकदन्तं शरणं व्रजामः। यं योगिनो योगबलेन साध्यं कुर्वन्ति तं कः स्तवनेन स्तौति अतः प्रणामेन सुसिद्धिदोस्तु तमेकदन्तं शरणं व्रजामः। गृत्समद उवाच एवं स्तुत्वा च प्रह्लाद देवाः समुनयश्च वै तूष्णीं भावं प्रपद्येव नन्रतुर्हर्षंयुताः सतानुवाच प्रीतात्मा ह्येकदन्तमस्तवयन् वै जगादतान् महाभागान् देवर्षीन् भक्तवत्सलः। एकदन्त उवाच प्रसन्नोऽस्मि च स्तोत्रेण सुरः शर्षिगणः किल वृणध्वं वरदोऽहं वो दास्यामि मनसीप्सितं भवत्कृतं मदीयं वै स्तोत्रं प्रीतिप्रदं मम भविष्यति न सन्देहः सर्वसिद्धिप्रदायकं यम यमिच्छति तं तं वै दास्यामि स्तोत्रपाठतः पुत्रपौत्रादिकं सर्वं
लभते धनधान्यकम् गजाश्वादिकमत्यन्तम् राज्यभोगं लभे ध्रुवम् मुक्तिं मुक्तिं च योगं वै लभते शान्तिदायकम् मारणोच्चाटनादीनि राज्यबन्धादिकं च यत् पठतां शृण्वतां नृणां भवेच्च बन्धदीनता एकविंशतिवारं च श्लोकाश्चैवैकविंशतिं पठते नित्यमेवं च दिनानि त्वेकविंशतिं न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु वै भवेत् असाध्यं साधयेन् मर्त्यः सर्वत्र विजयी भवेत् नित्यं यः पठते स्तोत्रं ब्रह्मभूतः स वै नरः तस्य दर्शनतः सर्वे देवाः पूता भवन्ति वै एवं तस्य वचः श्रुत्वा प्रकृष्टा देवतर्षयः ऊचुः कर्पुटाः सर्वे भक्तियुक्ता गजानन।